नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः दशकम् दशकम् इरुपत्यञ्च नरसिंहावतार म्भे घट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आकूर्णजगदण्ठकुण्ठकुहरो घोरस्तवा भूद्रव श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदापि श्रुतम् कम्बकश्चन कश्चन संबपादचरितोऽ्यम्भोजभूविष्टराद् दैत्यदिक्षु विसृष्टचक्षुषि महासंरम्भिणिस्तम्भद सम्भोध न मृगात्मकं न मनुजाकारम्ब पुस्ते विभो किं किं भीषणमेतदद्भुतमिति व्युभ्रान्तचित्ते सुरे विस्फूज्य धवळोऽग्ररोमविगसत् हरे नरसिंहमूर्तये नमः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्दा तप्त सडाके षडाकेसरप्रोत्कम्बप्रनिकुम्बिदाम्बरमहो जीयात्तवेदं बभु व्यातव्याप्तमहादरे सखमुखं घड्गोग्रवल्गन् दृश्यमानसु महादंष्ट्रायुगोटामरम् उत्सर्पध्वलिभङ्गभीषणहनु ह्रस्वस्तवीयस्तरग्रीवम् पीवरदोषदोद्गदनख दूरोल्बणम् व्योमो स्वाधन प्रध्वान निर्धावित स्पर्धालु नमामि भवदस्तन्नार सिंहं वपु नूनं विष्णुरयं निहन्यमुमिति भ्राम्यगदाभीषणं दैत्येन्द्रं समुपा न्द मधुदादोभ्यां वीरो निर्गलितोध घट्गवलगौ गृह्णन् विचित्रश्रमा व्यावृण्वन् पुनरापपाद भुवनग्रासोद्यतं त्वामहो भ्राम्यन्दतिजादमम् पुनरविप्रोद्गृह्य दोर्भ्यां जवा द्वारे धोर्युगे निपात्य नखराद्युद्घाय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगण रक्तावबद्धोत्सवम् पायम् पायमुदैरयो बहुजगत् संहारिसिंहारवान् तित्वा तं हतमाशुरक्तलहरी सिक्तो न मद्वष्मणि प्रत्युत्पत्त्य त्वयि व्यालोलशैलोत्करम् प्रोत्सर्पत् चराचरमहो दुस्तामवस्ताम् दधौ तावन् मां सव घोरान्ध्रमालाधरम् त्वामध्ये दुर्वार दुर्वारवम् अभ्येतुं न शशाकोऽपि भुवने दूरे स्थिता भीरव सर्वे शर्वविरिञ्जवासवमुखा प्रत्येकमस्तोषत भूयोऽपिक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पभये, कारुण्यभाराकुलम् शान्तस्त्वम् करमस्य मूर्त्रिसमधा स्तोत्रैरदोद्गायदस्तस्या कामदियोऽपि तेरितवरम् लोकाय चानुग्रहम् एवम् नाटितरौद्रचेष्टितविभो श्रितापनीयाभिद श्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धा कृते तत्तादृम् निखिलोत्तरम् पुनरहो स्वां परो प्रह्लादप्रिया हे मरुत्पुरपदे सर्वामयात्मा हिमा एवं नाडित रौद्रचेष्टित विभो श्रीतापनीया सर्वमहिमन् अत्यन्तशुद्धा कृते तत्तादृम् पुनरहो कस्त्वाम् परो लङ्घये प्रह्लादप्रिया हे मरुत्पुरपदे सर्वा मया प्रह्लादप्रिया हेमरुत्पुरपदे सर्वामयात्पाहि मा हरे गुरुवायुरपा शरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा